தசகம் 24, தசகம் 25. பிரஹ்லாத சரித்திரம், நரசிம்மாவதாரம். மதுசூதனா, பெரிய பன்றி வடிவம் கொண்ட தங்களால் ஹிரண்யாட்சன் கொல்லப்பட்டதால் அவனுடைய சகோதரன் இரண்யகசிபு உங்களை மிகவும் வெறுத்து கோபம் கொண்டு உம்மை வதம் செய்யப் போவதாக பிரதிஜை எடுத்துக்கொண்டான். அகிலமெங்கும் தங்களை தேடி அலைந்து நீர் அவனிடம் பயந்து ஒளிந்து கொண்டதாக கேலி செய்து தன் இருப்பிடம் திரும்பினான். ஆனால் அவனது மகன் பிரகலாதன் தன் தாயின் கர்ப்பத்தில் உள்ள போதே நாரத முனி தங்களுடைய மகிமைகளை போதித்ததால் பரம பக்திமானாக திகழ்ந்தான். கொடியவனான இரண்யகசிபு அசுரர்கள் இகழும் தங்கள் திருவடிகளில் தன் மகன் கொண்ட பக்தியை கண்டு வெகுண்டு அவனை பலவிதங்களில் அழித்துவிட தீர்மானித்து அவனால் இயலாமல் தங்கள் கருணையால் காப்பாற்றப்பட்டான். இறுதியில் தாங்கள் எங்கே இருக்கின்றீர்கள் என்ற கேள்விக்கு அருகிலிருந்த தூணை காட்டி கேட்டான். அதற்கு பிரகலாதன், ஆம், இங்கும் இருக்கிறார் என்று கூற, எனவே ஆத்திரமடைந்து தூணை பிளந்தான். அதன் பின்னர் ஹிரண்யகசிபுவின் வரம் அவன் கேட்டபடியே மரணமும் நிகழ்ந்தது அல்லவா? ஹிரண்யாட்சே போத்ரி பிரவரவபுஷா தேவபவசா ஹதே சோக क्रोध क्लपितधृतिरे तस्य सहजग हिरण्यप्रारम्भ कसिपुरमरारादिसदसि प्रतिज्ञामातेने तव किल वदार्थं मधुरिपो विधातारं घोरं सकलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगात्यै अनितनं वरं लब्ध्वा तृप्तो जगदिग भवन्नायकमिदं परीक्षुन्तन्निन्द्रात् अकरतदिवं त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिभोः बहिर्दृष्टेरन्तर्गदितहृदये सूक्ष्मवपुषा न तन्नुच्चैस्तत्र अखिलभुवनान्ते च मृगयन् प्रियायादं मत्वा सकलु जितगासीनिव वृधे ततोऽस्य प्रह्लाद समजनि सुदो गर्भवसतौ मुनेर्वीणापाणे रदिगदभवद्भक्तिमहिमा स वै जात्या दैत्य शिशुरपि समेत्य स्त्वयि रथिं गतस्त्वद्भक्तानां भरद परमोदाहरणतां सुरारीणां हास्यं तव चरणदास्यं निजसुते सदृष्ट्वा तुष्टात्मा कुरुभिरशिशिक्षच्चिरममुं गुरुप्रोक्तं चासा विदमिदमभद्राय दृढमिधि यपाकुर्वन् सर्वं तव चरणभक्तैव ववृते अधीतेषु श्रेष्ठं किमिति परिपृष्टे तदनये भवद्भक्तिं वर्याम् अभिगदति वर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमधिरस्येस्य विविधं वधोपायनस्मिन् व्यतनुत भवत्पादशरणे सशूलैरावित्तः दिग्गजगणैः महासर्पैर्दष्टोऽभ्यनसनकर हारविदुतः गिरीन्द्रावक्षिब्धो अहगपरमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः सङ्गाविष्ट स पुनरधितुष्टोऽस्य जनको पुरोक्त्या तद्गेहे किल वरुणवासैस्तमरुणत पुरोश्चासा नित्ये स पुनरनुगान्तैत्यतनयान् भवद्भक्तेस्तत्त्वं। परममपि विज्ञानमशिष पिता शृण्वन् बाल प्रकरमखिलं तस्तुतिपरं रुषान्तप्राहैनं कुलहतकस्ते फलमिति फलं मे वैकुण्ठस्तव च जगतां चापि सफलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगति। अरे क्वासौ क्वासौ सकलजगदात्मा हरिरिति प्रभिन्दे स्म स्तम्भं सलितकरवाळोदिति सुतः। अतः पश्चाद्विष्णो न किवति तुमि सोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडयमा। श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द।